नमस्ते प्रिय प्रेक्षकाः। अत्र वेदव्यासविरचितायाः भगवद्गीतायाः द्वितीय अध्यायात् समुद्धृतः 30तमः श्लोकः अत्र अहं पठामि। देही नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। अनन्तरं श्लोकस्य पदच्छेदः। देहि नित्यम् अवध्यः अयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि। अथ श्लोकस्य अन्वयः। हे भारत, सर्वस्य देहे अयं देहि नित्यम् अवध्यः भवति तस्मात् सर्वाणि भूतानि उद्दिश्य त्वं शोचितुं न अर्हसि। अनन्तरं श्लोकस्य सारांशः। हे भरतवंशजात अर्जुन, अयमात्मा अवयवरहितः नित्यश्च सर्वासु अवस्थासु अयमात्मा अवध्यः अस्ति। देहनाशे जाते अपि आत्मा न नश्यति। अतः भीष्मादिगुरून् उद्दिश्य त्वं व्यसनं मा कुरु इत्येव श्लोकस्य सारांशः। धन्यवादः।